सुधायानाथकाय विष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तरन्मने परिवेदन्वनो हेतिरस्मान् दृढक्तु विश्वतः अधो येषु स्तवारे अस्मन्निवेदितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्यक्षराय द्विषीमते पदीनां पतये नमो नमो बभ्रुषाय विद्याधिनेतानां पतये नमो नमो हरिकेशाय भवस्य हेते जगतां पतये नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैघोषाय कन्दयते पत्नीनरूपाय निषङ्गिणे श्रेयाणां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरते परिचरायारण्यानां पतये नमो नमः शुकाविभ्यो धिकागुंसद्भ्यो नमो नमः पुष्टिशिने निचराय कुलुञ्जानां पतये नमो नमः विष्णुमद्भ्यो धन्वादिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विशुद्धभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीस्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनेभ्यश्च वो नमः कर्मारेभ्यश्च वो नमो नमः उन्दिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वभ्यश्च वो नमो नमः मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शिखिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च जगदन्वने च नमो गिरिशाय च शिविविष्टाय च नमो नीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमः श्लोक्याय चापसान्याय च नमो वन्याय च गक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेयाय चासुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च सुरसेनाय च नमो रुन्द्रुभ्याय चाहरण्याय च नमो विष्णवे च प्रदृशाय च नमो